नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञमपारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययं तं, उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं, नमामि नित्यं क्षरमक्षरं तं, नमामि चिद्रूपममेयभावं, त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां, नमामि सोमेशमुमेशमादौ, नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सदसद्व्यतीतं, नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं, नमामि रूपाणि बहूनि धत्ते, यो विश्वगोप्ता सदसत्प्रणेता, नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं, तथा गतिं लोकसदाशिवो यः, आराधितो यश्च ददाति सर्वं, नमामि दानप्रियमीष्टदेवं, नमामि सोमेश्वरमस्वतन्त्र, उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्य मुमाधवं देववरं नमामि। नमाम्यजादीशपुरन्दरादि सुरासुरेरर्चितपादपद्मं, नमामि देवी मुखवादनानामीक्षार्थमक्षित्रितयं य इच्छ, पञ्चामृतैर्गन्धसुदीपधूपैर् विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि।